दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणा हनूमान् शत्रुसैन्यानां निहन्ता मरुतात्मजः। न रावणसहस्रं मे युद्धे प्रतिबलं भवेत्। शीलाभिस्तु प्रहरतः पादपैश्च सहस्रशः। दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणा हनूमान् शत्रुसैन्यानां निहन्ता मरुतात्मजः। न रावणसहस्रं मे युद्धे प्रतिबलं भवेत्। शीलाभिस्तु प्रहरतः पादपैश्च सहस्रशः। दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणा हनूमान् शत्रुसैन्यानां निहन्ता मरुतात्मजः। न रावणसहस्रं मे युद्धे प्रतिबलं भवेत्। शीलाभिस्तु प्रहरतः पादपैश्च सहस्रशः। दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणा हनूमान् शत्रुसैन्यानां निहन्ता मरुतात्मजः। न रावणसहस्रं मे युद्धे प्रतिबलं भवेत्। शीलाभिस्तु प्रहरतः पादपैश्च सहस्रशः। दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणा हनूमान् शत्रुसैन्यानां निहन्ता मरुतात्मजः। न रावणसहस्रं मे युद्धे प्रतिबलं भवेत्। शीलाभिस्तु प्रहरतः पादपैश्च सहस्रशः। दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणा हनूमान् शत्रुसैन्यानां निहन्ता मरुतात्मजः। न रावणसहस्रं मे युद्धे प्रतिबलं भवेत्। शीलाभिस्तु प्रहरतः पादपैश्च सहस्रशः। दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणा हनूमान् शत्रुसैन्यानां
निहन्ता मरुतात्मजः न रावणसहस्रं मे युद्धे प्रतिबलं भवेत् शीलाभिस्तु प्रहरतः पादपैश्च सहस्रशः दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणा हनूमान् शत्रुसैन्यानां निहन्ता मरुतात्मजः न रावणसहस्रं मे युद्धे प्रतिबलं भवेत् शीलाभिस्तु प्रहरतः पादपैश्च सहस्रशः दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणा हनूमान् शत्रुसैन्यानां निहन्ता मरुतात्मजः न रावणसहस्रं मे युद्धे प्रतिबलं भवेत् शीलाभिस्तु प्रहरतः पादपैश्च सहस्रशः दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणा हनूमान् शत्रुसैन्यानां निहन्ता मरुतात्मजः न रावणसहस्रं मे युद्धे प्रतिबलं भवेत् शीलाभिस्तु प्रहरतः पादपैश्च सहस्रशः दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणा हनूमान् शत्रुसैन्यानां निहन्ता मरुतात्मजः न रावणसहस्रं मे युद्धे प्रतिबलं भवेत् शीलाभिस्तु प्रहरतः पादपैश्च सहस्रशः दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणा हनूमान् शत्रुसैन्यानां निहन्ता मरुतात्मजः न रावणसहस्रं मे युद्धे प्रतिबलं भवेत् शीलाभिस्तु प्रहरतः पादपैश्च सहस्रशः दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणा हनूमान् शत्रुसैन्यानां निहन्ता मरुतात्मजः न रावणसहस्रं मे युद्धे प्रतिबलं भवेत्
शीलाभिस्तु प्रहरतः पादपैश्च सहस्रशः दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणा हनुमान् शत्रुसैन्यानां निहन्ता मरुतात्मजः न रावणसहस्रं मे युद्धे प्रतिबलं भवेत् शीलाभिस्तु प्रहरतः पादपैश्च सहस्रशः दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणा हनुमान् शत्रुसैन्यानां निहन्ता मरुतात्मजः न रावणसहस्रं मे युद्धे प्रतिबलं भवेत् शीलाभिस्तु प्रहरतः पादपैश्च सहस्रशः दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणा हनुमान् शत्रुसैन्यानां निहन्ता मरुतात्मजः न रावणसहस्रं मे युद्धे प्रतिबलं भवेत् शीलाभिस्तु प्रहरतः पादपैश्च सहस्रशः दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणा हनुमान् शत्रुसैन्यानां निहन्ता मरुतात्मजः न रावणसहस्रं मे युद्धे प्रतिबलं भवेत् शीलाभिस्तु प्रहरतः पादपैश्च सहस्रशः दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणा हनुमान् शत्रुसैन्यानां निहन्ता मरुतात्मजः न रावणसहस्रं मे युद्धे प्रतिबलं भवेत् शीलाभिस्तु प्रहरतः पादपैश्च सहस्रशः दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणा हनुमान् शत्रुसैन्यानां निहन्ता मरुतात्मजः न रावणसहस्रं मे युद्धे प्रतिबलं भवेत् शीलाभिस्तु प्रहरतः पादपैश्च सहस्रशः दासोऽहं कौसलेन्द्रस्य
रामस्याक्लिष्टकर्मणा हनुमान् शत्रुसैन्यानां निहन्ता मरुतात्मजः न रावणसहस्रं मे युद्धे प्रतिबलं भवेत् शीलाभिस्तु प्रहरतः पादपैश्च सहस्रशः दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणा हनुमान् शत्रुसैन्यानां निहन्ता मरुतात्मजः न रावणसहस्रं मे युद्धे प्रतिबलं भवेत् शीलाभिस्तु प्रहरतः पादपैश्च सहस्रशः दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणा हनुमान् शत्रुसैन्यानां निहन्ता मरुतात्मजः न रावणसहस्रं मे युद्धे प्रतिबलं भवेत् शीलाभिस्तु प्रहरतः पादपैश्च सहस्रशः दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणा हनुमान् शत्रुसैन्यानां निहन्ता मरुतात्मजः न रावणसहस्रं मे युद्धे प्रतिबलं भवेत् शीलाभिस्तु प्रहरतः पादपैश्च सहस्रशः दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणा हनुमान् शत्रुसैन्यानां निहन्ता मरुतात्मजः न रावणसहस्रं मे युद्धे प्रतिबलं भवेत् शीलाभिस्तु प्रहरतः पादपैश्च सहस्रशः दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणा हनुमान् शत्रुसैन्यानां निहन्ता मरुतात्मजः न रावणसहस्रं मे युद्धे प्रतिबलं भवेत् शीलाभिस्तु प्रहरतः पादपैश्च सहस्रशः दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणा हनुमान् शत्रुसैन्यानां निहन्ता मरुतात्मजः न
न रावणसहस्रं मे युद्धे प्रतिबलं भवेत्। शीलाभिस्तु प्रहरतः पादपैश्च सहस्रशः। दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणा हनुमान् शत्रुसैन्यानां निहन्ता मरुतात्मजः। न रावणसहस्रं मे युद्धे प्रतिबलं भवेत्। शीलाभिस्तु प्रहरतः पादपैश्च सहस्रशः। दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणा हनुमान् शत्रुसैन्यानां निहन्ता मरुतात्मजः। न रावणसहस्रं मे युद्धे प्रतिबलं भवेत्। शीलाभिस्तु प्रहरतः पादपैश्च सहस्रशः। दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणा हनुमान् शत्रुसैन्यानां निहन्ता मरुतात्मजः। न रावणसहस्रं मे युद्धे प्रतिबलं भवेत्। शीलाभिस्तु प्रहरतः पादपैश्च सहस्रशः। दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणा हनुमान् शत्रुसैन्यानां निहन्ता मरुतात्मजः। न रावणसहस्रं मे युद्धे प्रतिबलं भवेत्। शीलाभिस्तु प्रहरतः पादपैश्च सहस्रशः। दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणा हनुमान् शत्रुसैन्यानां निहन्ता मरुतात्मजः। न रावणसहस्रं मे युद्धे प्रतिबलं भवेत्। शीलाभिस्तु प्रहरतः पादपैश्च सहस्रशः। दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणा हनुमान् शत्रुसैन्यानां निहन्ता मरुतात्मजः। न रावणसहस्रं मे युद्धे प्रतिबलं भवेत्। शीलाभिस्तु प्रहरतः
पादपैश्च सहस्रशः दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणा हनूमान् शत्रुसैन्यानां निहन्ता मरुतात्मजः न रावणसहस्रं मे युद्धे प्रतिबलं भवेत् शीलाभिस्तु प्रहरतः पादपैश्च सहस्रशः दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणा हनूमान् शत्रुसैन्यानां निहन्ता मरुतात्मजः न रावणसहस्रं मे युद्धे प्रतिबलं भवेत् शीलाभिस्तु प्रहरतः पादपैश्च सहस्रशः दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणा हनूमान् शत्रुसैन्यानां निहन्ता मरुतात्मजः न रावणसहस्रं मे युद्धे प्रतिबलं भवेत् शीलाभिस्तु प्रहरतः पादपैश्च सहस्रशः दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणा हनूमान् शत्रुसैन्यानां निहन्ता मरुतात्मजः न रावणसहस्रं मे युद्धे प्रतिबलं भवेत् शीलाभिस्तु प्रहरतः पादपैश्च सहस्रशः दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणा हनूमान् शत्रुसैन्यानां निहन्ता मरुतात्मजः न रावणसहस्रं मे युद्धे प्रतिबलं भवेत् शीलाभिस्तु प्रहरतः पादपैश्च सहस्रशः दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणा हनूमान् शत्रुसैन्यानां निहन्ता मरुतात्मजः न रावणसहस्रं मे युद्धे प्रतिबलं भवेत् शीलाभिस्तु प्रहरतः पादपैश्च सहस्रशः दासोऽहं कौसलेन्द्रस्य
रामस्याक्लिष्टकर्मणा हनुमान् शत्रुसैन्यानां निहन्ता मरुतात्मजः न रावणसहस्रं मे युद्धे प्रतिबलं भवेत् शीलाभिस्तु प्रहरतः पादपैश्च सहस्रशः दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणा हनुमान् शत्रुसैन्यानां निहन्ता मरुतात्मजः न रावणसहस्रं मे युद्धे प्रतिबलं भवेत् शीलाभिस्तु प्रहरतः पादपैश्च सहस्रशः दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणा हनुमान् शत्रुसैन्यानां निहन्ता मरुतात्मजः न रावणसहस्रं मे युद्धे प्रतिबलं भवेत् शीलाभिस्तु प्रहरतः पादपैश्च सहस्रशः दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणा हनुमान् शत्रुसैन्यानां निहन्ता मरुतात्मजः न रावणसहस्रं मे युद्धे प्रतिबलं भवेत् शीलाभिस्तु प्रहरतः पादपैश्च सहस्रशः दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणा हनुमान् शत्रुसैन्यानां निहन्ता मरुतात्मजः न रावणसहस्रं मे युद्धे प्रतिबलं भवेत् शीलाभिस्तु प्रहरतः पादपैश्च सहस्रशः दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणा हनुमान् शत्रुसैन्यानां निहन्ता मरुतात्मजः न रावणसहस्रं मे युद्धे प्रतिबलं भवेत् शीलाभिस्तु प्रहरतः पादपैश्च सहस्रशः दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणा हनुमान् शत्रुसैन्यानां निहन्ता मरुतात्मजः
न रावणसहस्रं मे युद्धे प्रतिबलं भवेत् शीलाभिस्तु प्रहरतः पादपैश्च सहस्रशः दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणा हनुमान् शत्रुसैन्यानां निहन्ता मरुतात्मजः न रावणसहस्रं मे युद्धे प्रतिबलं भवेत् शीलाभिस्तु प्रहरतः पादपैश्च सहस्रशः दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणा हनुमान् शत्रुसैन्यानां निहन्ता मरुतात्मजः न रावणसहस्रं मे युद्धे प्रतिबलं भवेत् शीलाभिस्तु प्रहरतः पादपैश्च सहस्रशः दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणा हनुमान् शत्रुसैन्यानां निहन्ता मरुतात्मजः न रावणसहस्रं मे युद्धे प्रतिबलं भवेत् शीलाभिस्तु प्रहरतः पादपैश्च सहस्रशः दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणा हनुमान् शत्रुसैन्यानां निहन्ता मरुतात्मजः न रावणसहस्रं मे युद्धे प्रतिबलं भवेत् शीलाभिस्तु प्रहरतः पादपैश्च सहस्रशः दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणा हनुमान् शत्रुसैन्यानां निहन्ता मरुतात्मजः न रावणसहस्रं मे युद्धे प्रतिबलं भवेत् शीलाभिस्तु प्रहरतः पादपैश्च सहस्रशः दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणा हनुमान् शत्रुसैन्यानां निहन्ता मरुतात्मजः न रावणसहस्रं मे युद्धे प्रतिबलं भवेत् शीलाभिस्तु प्रहरतः
पादपैश्च सहस्रशः दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणा हनूमान् शत्रुसैन्यानां निहन्ता मरुतात्मजः न रावणसहस्रं मे युद्धे प्रतिबलं भवेत् शीलाभिस्तु प्रहरतः पादपैश्च सहस्रशः दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणा हनूमान् शत्रुसैन्यानां निहन्ता मरुतात्मजः न रावणसहस्रं मे युद्धे प्रतिबलं भवेत् शीलाभिस्तु प्रहरतः पादपैश्च सहस्रशः दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणा हनूमान् शत्रुसैन्यानां निहन्ता मरुतात्मजः न रावणसहस्रं मे युद्धे प्रतिबलं भवेत् शीलाभिस्तु प्रहरतः पादपैश्च सहस्रशः दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणा हनूमान् शत्रुसैन्यानां निहन्ता मरुतात्मजः न रावणसहस्रं मे युद्धे प्रतिबलं भवेत् शीलाभिस्तु प्रहरतः पादपैश्च सहस्रशः दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणा हनूमान् शत्रुसैन्यानां निहन्ता मरुतात्मजः न रावणसहस्रं मे युद्धे प्रतिबलं भवेत् शीलाभिस्तु प्रहरतः पादपैश्च सहस्रशः दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणा हनूमान् शत्रुसैन्यानां निहन्ता मरुतात्मजः न रावणसहस्रं मे युद्धे प्रतिबलं भवेत् शीलाभिस्तु प्रहरतः पादपैश्च सहस्रशः दासोऽहं कौसलेन्द्रस्य
रामस्याक्लिष्टकर्मणा हनुमान् शत्रुसैन्यानां निहन्ता मरुतात्मजः न रावणसहस्रं मे युद्धे प्रतिबलं भवेत् शीलाभिस्तु प्रहरतः पादपैश्च सहस्रशः दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणा हनुमान् शत्रुसैन्यानां निहन्ता मरुतात्मजः न रावणसहस्रं मे युद्धे प्रतिबलं भवेत् शीलाभिस्तु प्रहरतः पादपैश्च सहस्रशः दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणा हनुमान् शत्रुसैन्यानां निहन्ता मरुतात्मजः न रावणसहस्रं मे युद्धे प्रतिबलं भवेत् शीलाभिस्तु प्रहरतः पादपैश्च सहस्रशः दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणा हनुमान् शत्रुसैन्यानां निहन्ता मरुतात्मजः न रावणसहस्रं मे युद्धे प्रतिबलं भवेत् शीलाभिस्तु प्रहरतः पादपैश्च सहस्रशः दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणा हनुमान् शत्रुसैन्यानां निहन्ता मरुतात्मजः न रावणसहस्रं मे युद्धे प्रतिबलं भवेत् शीलाभिस्तु प्रहरतः पादपैश्च सहस्रशः दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणा हनुमान् शत्रुसैन्यानां निहन्ता मरुतात्मजः न रावणसहस्रं मे युद्धे प्रतिबलं भवेत् शीलाभिस्तु प्रहरतः पादपैश्च सहस्रशः दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणा हनुमान् शत्रुसैन्यानां निहन्ता मरुतात्मजः
न रावणसहस्रं मे युद्धे प्रतिबलं भवेत्। शीलाभिस्तु प्रहरतः पादपैश्च सहस्रशः। दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणा हनूमान् शत्रुसैन्यानां निहन्ता मरुतात्मजः। न रावणसहस्रं मे युद्धे प्रतिबलं भवेत्। शीलाभिस्तु प्रहरतः पादपैश्च सहस्रशः। दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणा हनूमान् शत्रुसैन्यानां निहन्ता मरुतात्मजः। न रावणसहस्रं मे युद्धे प्रतिबलं भवेत्। शीलाभिस्तु प्रहरतः पादपैश्च सहस्रशः। दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणा हनूमान् शत्रुसैन्यानां निहन्ता मरुतात्मजः। न रावणसहस्रं मे युद्धे प्रतिबलं भवेत्। शीलाभिस्तु प्रहरतः पादपैश्च सहस्रशः। दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणा हनूमान् शत्रुसैन्यानां निहन्ता मरुतात्मजः। न रावणसहस्रं मे युद्धे प्रतिबलं भवेत्। शीलाभिस्तु प्रहरतः पादपैश्च सहस्रशः। दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणा हनूमान् शत्रुसैन्यानां निहन्ता मरुतात्मजः। न रावणसहस्रं मे युद्धे प्रतिबलं भवेत्। शीलाभिस्तु प्रहरतः पादपैश्च सहस्रशः। दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणा हनूमान् शत्रुसैन्यानां निहन्ता मरुतात्मजः। न रावणसहस्रं मे युद्धे प्रतिबलं भवेत्। शीलाभिस्तु प्रहरतः
पादपैश्च सहस्रशः दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणा हनूमान् शत्रुसैन्यानां निहन्ता मरुतात्मजः न रावणसहस्रं मे युद्धे प्रतिबलं भवेत् शीलाभिस्तु प्रहरतः पादपैश्च सहस्रशः दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणा हनूमान् शत्रुसैन्यानां निहन्ता मरुतात्मजः न रावणसहस्रं मे युद्धे प्रतिबलं भवेत् शीलाभिस्तु प्रहरतः पादपैश्च सहस्रशः दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणा हनूमान् शत्रुसैन्यानां निहन्ता मरुतात्मजः न रावणसहस्रं मे युद्धे प्रतिबलं भवेत् शीलाभिस्तु प्रहरतः पादपैश्च सहस्रशः दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणा हनूमान् शत्रुसैन्यानां निहन्ता मरुतात्मजः न रावणसहस्रं मे युद्धे प्रतिबलं भवेत् शीलाभिस्तु प्रहरतः पादपैश्च सहस्रशः दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणा हनूमान् शत्रुसैन्यानां निहन्ता मरुतात्मजः न रावणसहस्रं मे युद्धे प्रतिबलं भवेत् शीलाभिस्तु प्रहरतः पादपैश्च सहस्रशः दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणा हनूमान् शत्रुसैन्यानां निहन्ता मरुतात्मजः न रावणसहस्रं मे युद्धे प्रतिबलं भवेत् शीलाभिस्तु प्रहरतः पादपैश्च सहस्रशः दासोऽहं कौसलेन्द्रस्य
रामस्याक्लिष्टकर्मणा हनुमान् शत्रुसैन्यानां निहन्ता मरुतात्मजः न रावणसहस्रं मे युद्धे प्रतिबलं भवेत् शीलाभिस्तु प्रहरतः पादपैश्च सहस्रशः दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणा हनुमान् शत्रुसैन्यानां निहन्ता मरुतात्मजः न रावणसहस्रं मे युद्धे प्रतिबलं भवेत् शीलाभिस्तु प्रहरतः पादपैश्च सहस्रशः दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणा हनुमान् शत्रुसैन्यानां निहन्ता मरुतात्मजः न रावणसहस्रं मे युद्धे प्रतिबलं भवेत् शीलाभिस्तु प्रहरतः पादपैश्च सहस्रशः दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणा हनुमान् शत्रुसैन्यानां निहन्ता मरुतात्मजः न रावणसहस्रं मे युद्धे प्रतिबलं भवेत् शीलाभिस्तु प्रहरतः पादपैश्च सहस्रशः दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणा हनुमान् शत्रुसैन्यानां निहन्ता मरुतात्मजः न रावणसहस्रं मे युद्धे प्रतिबलं भवेत् शीलाभिस्तु प्रहरतः पादपैश्च सहस्रशः दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणा हनुमान् शत्रुसैन्यानां निहन्ता मरुतात्मजः न रावणसहस्रं मे युद्धे प्रतिबलं भवेत् शीलाभिस्तु प्रहरतः पादपैश्च सहस्रशः दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणा हनुमान् शत्रुसैन्यानां निहन्ता मरुतात्मजः
न रावणसहस्रं मे युद्धे प्रतिबलं भवेत्। शीलाभिस्तु प्रहरतः पादपैश्च सहस्रशः। दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणा हनूमान् शत्रुसैन्यानां निहन्ता मरुतात्मजः। न रावणसहस्रं मे युद्धे प्रतिबलं भवेत्। शीलाभिस्तु प्रहरतः पादपैश्च सहस्रशः। दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणा हनूमान् शत्रुसैन्यानां निहन्ता मरुतात्मजः। न रावणसहस्रं मे युद्धे प्रतिबलं भवेत्। शीलाभिस्तु प्रहरतः पादपैश्च सहस्रशः। दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणा हनूमान् शत्रुसैन्यानां निहन्ता मरुतात्मजः। न रावणसहस्रं मे युद्धे प्रतिबलं भवेत्। शीलाभिस्तु प्रहरतः पादपैश्च सहस्रशः। दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणा हनूमान् शत्रुसैन्यानां निहन्ता मरुतात्मजः। न रावणसहस्रं मे युद्धे प्रतिबलं भवेत्। शीलाभिस्तु प्रहरतः पादपैश्च सहस्रशः। दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणा हनूमान् शत्रुसैन्यानां निहन्ता मरुतात्मजः। न रावणसहस्रं मे युद्धे प्रतिबलं भवेत्। शीलाभिस्तु प्रहरतः पादपैश्च सहस्रशः।